गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः परं ब्रह्म तस्मै श्रीगुरवे नमः शुक्लाम्बरधरं विष्णुं शिशुवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविज्ञोपसन्तये सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रीसरस्वती अष्टोत्तरशतनामावली ॐ सरस्वत्यै नमः ॐ महाभद्रायै नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ पद्माक्षै नमः ॐ पद्मवक्त्रकायै नमः ॐ शिवानुजायै नमः ॐ पुस्तकभृते नमः ॐ ज्ञानमुद्रायै नमः ॐ रमायै नमः ॐ परायै नमः ॐ कामरूपायै नमः ॐ महाविद्यायै नमः ॐ महापातकनाशिन्यै नमः ॐ महाश्रयायै नमः ॐ मालिन्यै नमः ॐ महाभोगायै नमः ॐ महाभुजायै नमः ॐ महाभागायै नमः ॐ महोत्साहाय नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दितायै नमः ॐ महाकाल्यै नमः ॐ महापाशायै नमः ॐ महाकारायै नमः ॐ महाङ्कुशायै नमः ॐ पीतायै नमः ॐ विमलायै नमः ॐ विश्वायै नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकायै नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखाविभूषितायै नमः ॐ सात्र्यै नमः ॐ सुरसायै नमः ॐ देव्यै नमः ॐ दिव्यालङ्कारभूषितायै नमः ॐ वाग्देव्यै नमः ॐ वसुधाय नमः ॐ तीव्रायै नमः ॐ महाभद्रायै नमः ॐ महाबलायै नमः ॐ भोगदायै नमः ॐ भारत्यै नमः ॐ भामायै नमः ॐ गोविन्दायै नमः ॐ गोमत्यै नमः ॐ शिवायै नमः ॐ जटिलायै नमः ॐ विन्ध्यवासायै नमः ॐ विन्ध्याचलविराजितायै नमः ॐ चण्डिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्म्यै नमः ॐ ब्रह्मज्ञानैकसाधनायै नमः ॐ सौदामिन्यै नमः ॐ सुधामूर्त्यै नमः ॐ सुभद्रायै नमः ॐ सुरपूजितायै नमः ॐ सुवासिन्यै नमः ॐ सुनासायै नमः ॐ विनिद्रायै नमः ॐ पद्मलोचनायै नमः ॐ विद्यारूपायै नमः ॐ विशालाक्षै नमः ॐ ब्रह्मजायायै नमः ॐ महाफलायै नमः ॐ त्रयीमूर्तयै नमः ॐ त्रिकालज्ञायै नमः ॐ त्रिगुणायै नमः ॐ शस्त्ररूपिण्यै नमः ॐ सुम्भासुरप्रमथिन्यै नमः ॐ सुभदायै नमः ॐ सर्वात्मिकायै नमः ॐ रक्तबीजनिहन्त्रयै नमः ॐ चामुण्डायै नमः ॐ अम्बिकायै नमः ॐ मुण्डकाय प्रहरणायै नमः ॐ धूम्रलोचनमर्दनायै नमः ॐ सर्वदेवस्तुतायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृतायै नमः ॐ कालरात्र्यै नमः ॐ कलाधारायै नमः ॐ ॐसौभाग्यदायिन्यै नमः ॐ वाग्देव्यै नमः ॐ वरारोहायै नमः ॐ वाराह्यै नमः ॐ वारिजासनायै नमः ॐ चित्राम्बराय नमः ॐ चित्रगन्धायै नमः ॐ चित्रमाल्यविभूषितायै नमः ॐ कान्तायै नमः ॐ कामप्रदायै नमः ॐ वन्द्यायै नमः ॐ विद्याधरसुपूजितायै नमः ॐ श्वेताननायै नमः ॐ नीलभुजायै नमः ॐ चतुर्वर्गफलप्रदायै नमः ॐ चतुराननसाम्राज्यायै नमः ॐ रक्तमध्यायै नमः ॐ निरञ्जनायै नमः ॐ हंसासनायै नमः ॐ नीलजङ्घायै नमः ॐ ब्रह्मविष्णुसेवात्मिकायै नमः इति श्रीसरस्वती अष्टोत्तरशतनामावलिः श्रीसरस्वती द्वादश नाम सरस्वतीमहं वन्दे वीणा वीणापुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी प्रथमम् भारती नाम च सरस्वती तृतीयम् शारदा देवी चतुर्थम् हंसवाहिनी पञ्चमम् जगती ख्याता षष्ठम् वागीश्वरी तथा कौमारी सप्तमं प्रोक्तमष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः सर्वसिद्धिकरी तस्य प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती इति श्रीसरस्वती द्वादशनामस्तोत्रम् शारद नीरदेन्दुघनसार पटीरमराळमल्लिकाहार तुषार फेनरजताचलकासफणीश शुभाकारतनुप्पुनिन्नुमदिगानगयन्नडुकल्गुभारती सरस्वति नमस्तुभ्यम् वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पद्मपत्रविशालाक्षिपद्मकेसरिवर्णनि नित्यं पद्मालयाम् देवी सामाम् पातु सरस्वती सरस्वतीं सत्यवासां सुधां सुसमविग्रहां स्फटिकाक्षस्रजं पद्मं पुस्तकञ्च सुखं करैः चतुर्भिर्धदतीं देवीं चन्द्रबिम्बसमाननाम् वल्लभामखिलार्धानां वल्लकीवादनप्रीत्याम् भरतीम् भावये भाविताम् हृदये सद्भिः भामिनी परमेष्ठिनः चतुर्भुजाम् चन्द्रवर्णाम् चतुराननवल्लभाम् आराधयामि वाणीं ताम् आश्रितार्थप्रदायिनीम् कुन्दप्रसूनरदनाम् मन्दस्मितसुभाननां गन्धर्वपूजितां वन्दे नीरजासनवल्लभां या कुन्देन्दु तुषारहारधवला या सुभ्रवस्त्रान्विता। या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभुतिबिर्देवै सदा पूजिता सा पातु सरस्वती भगवती निःशेषजाड्यापहा बुद्धिम् देहि यशो देहि कवित्वम् देहि देहि मे मृडत्वम् च हरेर्देवी त्राहि माम् शरणागतम् इति श्रीसरस्वतीस्तोत्रीसरस्वतीदेव्यै श्री नमः प्रसादम् शिरसा गृह्णामि यदक्षरपदभ्रष्टम् मात्रा हीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देवि नारायणि नमोऽस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणा समर्पयामि स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीम् महीषः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु सर्वे जनाः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु ॐ शान्तिः शान्तिः शान्तिः